श्री श्रीजगन्नाथाष्टकं श्री पुरी जगन्नाथाष्टकम् पुरीनाथं जगन्नाथं बलभद्रसुभद्रया विराजन्तं रमानाथं दारुब्रह्म हरिं भजे नीलाम्बरधरं देवं नीलाचलनिवासिनं महोदधिसमीपस्थं जगन्नाथं भजाम्यहं कलिङ्ग उत्कले रम्ये कोणाका नितोरगे भुवनेशरने जगन्ना भजम्यह ब्रह्मणस्वाजया विश्वर्मण निर्मता प्रभो दारुमूर्तिमपूर्णान्तं जगन्नाथं भजाम्यहम् अपूर्णोऽपि सुपूर्णस्त्वं पूर्णात्पूर्णमुदत्स्यते अपोढाशेषविष्णोसि विश्वरूपोऽसि नमः यात्राख्याता जगत्यहो द्वितीयायां तिथौ स्वामिन् जगन्नाथ नमोऽस्तु ते नन्दिघोषस्थमिशानम् गुडोचीमन्दिरस्थितम् महाप्रसादसन्तुष्टम् महाप्रभुमहं भजे राजाधिराजपूज्यं त्वां जयमङ्गलसंस्तुतम् चराचरेश्वखण्डं श्रीजगन्नाथं नुमोद्वयम् अखण्डानन्दगिर्याख्य स्वामिनेरितमष्टकम् जगन्नाथकृपाप्राप्तं कामितार्थप्रदायकम् श्रीजगन्नाथाष्टक संपूर्ण जय जगन्नाथ भगवाने की जय ओ जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ पूरी जगन्नाथ भगवान की जय जय जगन्नाथ भगवान की जय देहो जगन्नाथ भगवान हर हर महादेव ਜੈ ਹੋ ਜੈ ਹੋ ਜੈ ਹੋ ਜੈ ਜਗਨਨਾਥ ਜੈ ਜਗਨਨਾਥ ਜੈ ਜਗਨਨਾਥ